प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ल्याः प्रगतिमैदान इत्येतस्मिन् स्थले ऐषमः वर्ल्ड फूड इंडिया इत्यस्य विशेषायोजनस्य कुर्यात् उद्घाटनम्। 80तः अधिकदेशानां 200-संख्याकाः प्रतिभागिनः अत्र कुर्युः प्रतिभागिताम्। पञ्चसु निर्वाचनपरेषु राज्येषु राजनीतिपरः तापः प्रवर्धमानः। भाजपा इत्येतस्य दलस्य वरिष्ठनेता अमित शाहः अद्य छत्तीसगढ़ राज्ये स्वदलस्य संकल्पपत्रस्य कुर्यात् विमोचनम्। अपरत्र कांग्रेसदलाध्यक्षः मल्लिकार्जुन खड़गेः अभनपुर-चन्द्रपुर स्थलयोः मतदातृवर्गं स्वदलपक्षे कर्तुं प्रयतेत। दिल्ल्याः राष्ट्रीय राजधानी क्षेत्रस्य च वायुस्तरः जातः विषाक्तः। कुत्सितवायुस्तरवशात् प्राथमिक विद्यालयाः दिवसद्वयं यावत् पिहितीकृताः। प्रदूषणनैयून्यं तावत् अपेक्ष्यमाणम्। इस्राएल सैन्यबलेन गाजा क्षेत्रं साकल्येन आवृतमस्ति। जर्मनी देशेन हमास इत्येषः आतङ्किसमूहः प्रतिबन्धितः। संयुक्त राज्य अमेरिकीयः विदेशमन्त्री एंटनी ब्लिंकन इत्यसौ प्राप्तः स्यात् तेल अवीव नगरीम्। क्रीडावार्तासु अन्ताराष्ट्रीय क्रिकेट परिषदः एकदिवसीय विश्वचषक प्रतियोगितायाः उपान्त्यचक्रे प्रभाविरीत्या प्रविष्टम् अभवत् भारतम्। मुम्बईनगर्याः वानखेडे क्रीडाङ्गणे ह्यः श्रीलङ्कादलस्य कृतं 2+300 धावनाङ्कैः मानवर्धनम्। अद्य तावत् उपान्त्यचक्रे प्रवेशार्थं स्वसंभावनां प्रबलयितुं नीदरलैण्ड्दलविरुद्धं विजयम् अपेक्षेत अफगानिस्तानदलम्। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ल्याः प्रगतिमैदान इत्येतस्मिन् स्थले ऐषमः वर्ल्ड फूड इंडिया इत्येतत् आयोजनम् उद्घाटयेत्। एतस्मिन् कार्यक्रमे प्रमुख खाद्य प्रसंस्करण समवायानां कार्यपालकानुधिकारिणः समेत्य 80तः अधिकाः प्रतिभागिनः उपस्थिताः भवेयुः। वर्ल्ड फूड इंडिया इत्यस्य एतस्मिन् संस्करणे नीदरलैण्ड देशः सहभागिदेशत्वेन अथ जापान वियतनाम देशौ आकर्षणदेशत्वेन चिताः सन्ति। वर्ल्ड फूड इंडिया इत्येतत् आयोजनं वैश्विकहितधारकाणां समक्षम् एतत् क्षेत्रगतं भारतीय क्षमता प्रदर्शनपरम् अस्ति। एतस्मिन् विशिष्टे आयोजने प्रशासनस्य 11 मन्त्रालयाः अथ तत्तन्मन्त्रालयसम्बद्धाः स्वायत्तसंस्थाः च विशेषतः सज्जाः अवलोकिताः स्युः। अत्र वैदेशिकाः अपि अनेके प्रतिनिधयः सम्मिलिताः भवेयुः, यत्र 10 वैदेशिकमन्त्रिस्तरीयाः जनाः अथ आधिकारिकाणि प्रतिनिधिमण्डलानि अपि सम्मिलितानि भवेयुः। एतस्मिन् विशिष्टे आयोजने श्री अन्न इत्येतेन निर्मितेभ्यः भोज्यपदार्थेभ्यः अपि अत्र प्रदर्शनं दरीद्रष्टुं शक्येत। प्रधानमंत्री नरेंद्र मोदी गतदिने छत्तीसगढ़ राज्यस्य यात्रायां कांकेरस्थलं प्राप्नोत्। तत्र विजयसङ्कल्पमहासभां सम्बोधयन् सः कांग्रेसदलं भृशम् आलोचितवान्। तेन कथितं यत् राज्ये कांग्रेस प्रशासनस्य कार्यनीतिम् अवलोक्य छत्तीसगढ़ राज्यस्य जनता छत्तीसगढ़े अस्माकं प्रशासनं निर्मातुं सङ्कल्पं करोति इति। आपने बीते 5 साल में कांग्रेस सरकार की नाकामी देखी है। इन 5 वर्षों में कांग्रेस के नेताओं की कोठियां, उनके बंगले, उनकी कारें, इन्हीं का विकास हुआ है। कांकेर के, बस्तर के गरीब, दलित, पिछड़े, आदिवासी परिवारों को क्या मिला? तंग आ गया छत्तीसगढ़ का एक एक मेरा भाई बहन, बस्तर का एक एक मेरा भाई बहन। आज पूरा छत्तीसगढ़ कह रहा है, औ नहीं साहेबो, औ नहीं सहीबो, औ नहीं सहीबो,
बदल के रही वो। तत्रैव प्रधानमन्त्रिणा उक्तं यत् भाजपादलस्य सङ्कल्पः छत्तीसगढराज्यस्य अभिज्ञानस्य सुदृढीकरणम् अस्ति। अथ भाजपादलं निर्धनानां, वञ्चितानाम्, आदिवासीवर्गीयाणाम् उत्थानाय सङ्कल्पितम् अस्ति। प्रधानमन्त्री उक्तवान् यत् अस्माकं प्रशासनं छत्तीसगढराज्यं देशस्य उत्कृष्टेषु 5 राज्येषु विकसितुं प्रतिबद्धमस्ति इति। भाजपा का संकल्प छत्तीसगढ़िया पहचान को सशक्त करने का है। भाजपा का संकल्प हर गरीब, आदिवासी, पिछड़े के हितों की रक्षा करना है। भाजपा का संकल्प छत्तीसगढ़ को देश के टॉप राज्यों में लाने का है। छत्तीसगढ़राज्ये चरणद्वये आयोज्यमानाय विधानसभा निर्वाचनाय प्रचाराभियानं सवेगमस्ति प्रवर्तमानम्। एतस्मिन् क्रमे केन्द्रीयगृहमन्त्री अथ भाजपादलस्य वरिष्ठनेता अमितशाहः अद्य छत्तीसगढ़राजधान्यां रायपुरनगरे दलीयस्य सङ्कल्पपत्रस्य विमोचनं कुर्यात्। एतदवसरे अमितशाहं समेत्य प्रदेशप्रभारी ओम माथुरः, प्रदेशाध्यक्षः अरुण सावः, छत्तीसगढ़राज्यस्य पूर्वमुख्यमन्त्री डॉक्टर रमन सिंहः च उपस्थिताः भविष्यन्ति। अमितशाहः तत्र कबीरधाम्नि विजयसङ्कल्पयात्राम् अपि सम्बोधयेत्। तत्रैव छत्तीसगढ़ विधानसभा निर्वाचनस्य प्रथमचरणस्य 20 विधानसभासनेभ्यः प्रचाराय कतिपयदिनानि एव अवशिष्टानि। सर्वराजनीतिकदलानि स्वीयान् उत्कृष्टप्रचारकान् निर्वाचनकार्ये योजयन्ति। अद्य तावत् कांग्रेसदलाध्यक्षः मल्लिकार्जुनः खड्गेः छत्तीसगढ़राज्ये स्वीयदलस्य प्रचारं कुर्यात्। सः छत्तीसगढ़राज्यस्य अभनपुर, चन्द्रपुर इति स्थानयोः जनसभां सम्बोधयेत्। केन्द्रीय गृहमन्त्री अमितशाहः बृहस्पतिवासरे हरियाणाराज्यस्य कर्नाल जनपदे अन्त्योदयसम्मेलने आयुष्मान् भारत चिरायु इत्येतस्याः योजनायाः उद्घाटनं कृतवान्। अत्रावसरे केन्द्रीय गृहमन्त्री अमितशाहः सार्वजनिकीं प्रचारयात्रां सम्बोधयन् उक्तवान् यत् कांग्रेसदलेन स्वतन्त्रतायाः अनेकवर्षाणि यावत् राममन्दिरस्य निर्माणाय नैव आयासितम्। गृहमन्त्री उक्तवान् यत् जनता प्रधानमन्त्रिणं मोदिनं द्वितीयवारं प्रधानमन्त्रित्वेन अचिनोत्। अतः खलु प्रधानमन्त्रिणा अधुना जनतायाः अभिलाषाः पूर्णतां प्रति नीताः। केन्द्रीय गृहमन्त्री अमितशाहः उक्तवान् यत् विगतेभ्यः 9 वर्षेभ्यः हरियाणाराज्ये क्रान्तिकारी परिवर्तनम् आगतम्। विपक्षमालक्ष्य सः उक्तवान् यत् कांग्रेसदलं न तु हरियाणाराज्यस्य साहाय्योद्धारं कर्तुं शक्नोति न च देशस्य अपि। रक्षामन्त्री राजनाथ सिंहः बेङ्गलूरुनगरे ऐषमः इंडिया मैन्युफैक्चरिंग शो इति भारतनिर्मितिसम्बद्धं कार्यक्रमं सम्बोधयन् उक्तवान् यत् कस्यचित् देशस्य विकासे तत्रत्यम् इंडस्ट्रीज इत्येतेषाम् अर्थात् उद्योगसमवायानाम् अतिमहत्त्वं भवति। स एतदपि उक्तवान् यत् देशस्य सांस्कृतिकरिक्थस्य संरक्षणाय दक्षिणभारतस्य विशेषस्थानमस्ति इति। दिल्ली अगर पॉलिटिकल कैपिटल है, बेंगलुरु देश का टेक्नोलॉजी कैपिटल है। इंडिया मैन्युफैक्चरिंग शो के माध्यम से मैं भारत की और विशेष तौर पर साउथ इंडिया की रिच इकोनॉमिक लेगेसी को देख पा रहा हूं। भारत का सदर्न पार्ट हमेशा से प्रॉस्परस रहा है। राष्ट्र की कल्चरल हेरिटेज को सिक्योर रखने के लिए मैं दक्षिण भारत यानी साउथ इंडिया को भारत का एक कल्चरल फोर्ट्रेस मानता हूं, सांस्कृतिक दुर्ग मानता हूं। केन्द्रीय शिक्षा कौशल विकास मंत्री धर्मेन्द्र प्रधानः नवंबर मासस्य प्रथमदिनाङ्कतः तृतीयदिनाङ्कं यावत् संयुक्त अरब अमीरातस्य यात्रायाम् अस्ति। अत्रावसरे गतदिने केन्द्रीय शिक्षा मंत्री तत्रत्य विदेशमन्त्रिणं शेख अब्दुल्ला बिन जायद अल नहयान इत्येतं मिलितवान्।
तत्रैव केन्द्रीयशिक्षामन्त्री धर्मेन्द्रप्रधानः आबुधाबी इत्यत्र निर्मीयमाणस्य BAPS इत्यस्य श्रीस्वामिनारायणमन्दिरस्य दर्शनाय गतवान्। एतत् मन्दिरं भारतात् बहिः सर्वतः बृहत् अथ च सर्वोत्कृष्टं किं वा सनातनमन्दिरेषु अन्यतमं भविष्यति। अवधातव्यमस्ति यत् एतस्य मन्दिरस्य निर्माणकार्यं 24-2000 यावत् पूर्णं भविष्यति। श्रीराम जन्मभूमि परिसरे निर्मितं भव्यं दिव्यं च राममन्दिरं यथाकालं साकारं जायमानं तथैव हि अयोध्यां प्रति आगम्यमानानां पर्यटकानां सौविध्यं सुरक्षां च आधृत्य राज्यप्रशासनं सर्वविधव्यवस्थाम् अन्तिमक्रमं यावत् प्रापयदस्ति। एतस्मिन्नेव क्रमे श्रीरामजन्मभूमितीर्थक्षेत्रन्यासस्य महासचिवः चम्पतरायः अथ आरक्षिमहानिरीक्षकः प्रवीणकुमारः श्रीरामजन्मभूमिपरिसरं निकषात् 12,000 वर्गफीट् परिमिते क्षेत्रे 11 कोटिरूप्यकैः निर्मीयमाणस्य आरक्षिनियन्त्रणकक्षस्य वैदिकमन्त्रोच्चारपुरस्सरं शिलान्यासं कृतवन्तौ। वस्तुतः निर्मीयमाणः आरक्षिनियन्त्रणकक्षः एषः रामजन्मभूमिपरिसरस्य अत्यन्तं समीपे अस्ति, अतः सुरक्षादृष्ट्या एतस्य अतीव माहात्म्यं स्यात्। एतस्मिन् आरक्षिनियन्त्रणकक्षे तावत् एतादृशी अत्याधुनिकी व्यवस्था कल्प्यमाना अस्ति यया कस्यचिदपि आह्वानस्तरस्य सामुख्यं सर्वथा दृढतया कर्तुं शक्येत इति। राम जन्मभूमि के निकटतम होना चाहिए ताकि किसी भी परिस्थिति का सामना बहुत कम समय में किया जा सके। उसके लिए ये स्थान सब प्रकार से उत्तम है। बहुत प्रसन्नता की बात है आज इस स्थान पर भूमि पूजन हुआ। दिल्ल्याम् अद्यापि प्रदूषणस्तरः अत्यन्तं निकृष्टश्रेण्याम् आगतः अस्ति। वायुगुणवत्तायां क्षयकारणेन दिल्ल्याः राष्ट्रियराजधानीक्षेत्रस्य च प्राथमिकविद्यालयेभ्यः दिनद्वयं यावत् अर्थात् नवम्बर् मासस्य 3 दिनाङ्कतः 4 दिनाङ्कं यावत् पिधानपरः निर्देशः प्रकाशितः अस्ति। एतस्मिन् अवधौ विद्यार्थिनां कक्षाः अध्यन्तर्जालं भविष्यन्ति। वर्धमानेन प्रदूषणेन तावत् विशेषरूपेण बालाः वृद्धाः च अनेकाः समस्याः सम्मुखीकुर्वन्तः सन्ति। कथ्यमानमस्ति यत् दिल्ल्यां प्रदूषणन्यूनतायाः अवसरः अधुना नास्ति। अवधातव्यं यत् दिल्लीं समेत्य देशस्य प्रमुखेषु 4 महानगरेषु अपि वायुप्रदूषणे निरन्तरं वृद्धिः दृष्टिं गता। इस्रायेल् हमास इत्येतयोः मिथः 28 दिनेभ्यः संघर्षः सततं प्रवर्तमानः। इस्रायेल् सैन्यबलं तत्र अनवरतं गाज़ा क्षेत्रे आक्रमणं कुर्वत् हमास समूहं समापयितुं तत्परम् अवलोक्यते। सूच्यते यत् इस्रायेल् सैन्यबलेन गाज़ा क्षेत्रं साकल्येन आवृतीकृतमस्ति। जर्मनी देशेन तावत् हमास इत्येषः आतङ्किसमूहः प्रतिबन्धितः। सहैव संयुक्तराज्यामेरिकीयः विदेशमन्त्री एण्टनी ब्लिङ्कन् इत्यसौ अद्य तेल् अवीव् नगरीं प्राप्तः स्यात् इत्यपि सूचना। क्रीडावार्तासु अन्ताराष्ट्रिय क्रिकेट् परिषदः एकदिवसीय विश्वचषक प्रतियोगितायाः उपान्त्यचक्रे प्रभाविरीत्या भारतं प्रविष्टम् अभवत्। मुम्बईनगर्याः वानखेडे क्रीडाङ्गणे भारतीयदलेन ह्यः श्रीलङ्कादलस्य कृतं 2,300 धावनाङ्कैः मानमर्दनं। पूर्वं क्रीडता भारतीयदलेन 8 स्तोभहानिपुरस्सरं 57,300 धावनाङ्काः अर्जिताः आसन्। यदीयप्रत्युत्तरे भारतीयतीव्रकन्दुकक्षेपकाणां विशेषतः स्पर्धापुरुषस्य मोहम्मद शमी इत्यस्य समक्षं श्रीलङ्कादलं नतमस्तकं भूत्वा केवलं 55 धावनाङ्कानामेव उपार्जनं कर्तुं शक्तमभवत्। एवं विश्वचषकप्रतियोगितायाम् उपान्त्यचक्रे स्वस्थानं भारतीयदलेन सुनिश्चितम् अस्ति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।